Subscribe to Avadhana Saraswati Peetham YouTube channel. नमो ओ महत्यो नमो अर्भकेभ्यो नमो युवभ्य नम आसिनेभ्यः अवधान महोदय हरिः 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 वरः पादत्रयेषु हरिशब्दं अर्थभेदेन प्रयुज्य चतुर्थपादे वरशब्दं प्रयुज्य परिणेतुं सन्नद्धस्य आधुनिकवरस्य लक्षणान् वर्णयन्तु भवन्तः हरिः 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 वरः पादत्रयेषु हरिशब्दं अर्थभेदेन प्रयुज्य चतुर्थपादे वरशब्दं प्रयुज्य परिणेतुं सन्नद्धस्य आधुनिकवरस्य लक्षणान् वर्णयन्तु भवन्तः इति मम प्रार्थना हरिवच्चञ्चलशीलः हरिवच्चञ्चलशीलः हरिवच्च नितान्तकुटिलचारी भोः हरिवच्च नितान्तकुटिलचारी भोः हरिवत्प्लवनगुणाढ्यः हरिवत्प्लवनगुणाढ्यः हरिवद्वर एव तं च हरिरव्यात् हरिवत् प्लवनगुणाढ्यः हरिवद्वर एव हरिवद्वर एव तं च हरिरव्यात् हरिवत् चञ्चलशीलः हरिवच्च नितान्तकुटिलचारी भोः हरिवत्प्लवनगुणाढ्यः हरिवद्वर एव पञ्च हरिरव्यात् Subscribe to Avadhana Saraswati Peetham YouTube channel. Like and share this video.